श्री गुरुभ्यो नमः हरिः ओम। अथ श्रीमदानन्दतीर्थ भगवत्पादाचार्य विरचित श्री ब्रह्मसूत्राणुभाष्ये प्रथमोऽध्यायः। नारायणं गुणैः सर्वै उदीर्णं दोषवर्जितं ज्ञेयं गम्यं गुरुंश्चापि नत्वा सूत्रार्थ उच्यते। विष्णुरेव विजिज्ञास्यः सर्वकर्तागमोदितः समन्वयाधीक्षतेश्च पूर्णानन्दोऽन्तरः कवत् प्रणेता ज्योतिरित्याद्यैः प्रसिद्ध्यैरन्यवस्तुषु उच्यते विष्णुरेवैकः सर्वैः सर्वगुणत्वतः सर्वगोत्थानियन्ता च दृश्यत्वाद्योज्जितः सदा विश्वजीवान्तरत्वाद्यैः लिङ्गैः सर्वैर्युतः स हि सर्वाश्रयपूर्णगुणः सोऽक्षरः सन्हृदब्जगः सूर्यादिभासकप्राण प्रेरको दैवतैरपि ज्ञेयो न वेद्यैः शूद्राद्यैः कम्पकोऽन्यश्च जीवतः पतित्वादिगुणैर्युक्तः तदन्यत्र च वाचकैः मुख्यतः सर्वशब्दैश्च वाच्य एको जनार्दनः अव्यक्तकर्मवाक्यैश्च वाच्य एको अमितात्मकः अवान्तरं कारणं च प्रकृतिशून्यमेव च इत्याद्यन्यत्र नियतैः अपि मुख्यतयोदितः शब्दैरतो अनन्तगुणो यच्छब्दायोगवृत्तयः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचित श्रीब्रह्मसूत्राणुभाष्ये प्रथमोऽध्यायः। सम्पूर्णम् श्रीकृष्णार्पणमस्तु।